उपस्थितेभ्यः सर्वेभ्यः नमो नमः। अस्मिन् नवरात्रस्य पावनसन्दर्भे सर्वादौ प्रतिदिनवत् नवदुर्गाविषये अहं किञ्चित् बोधयामि। हिन्दुधर्मविश्वासेन शाक्तेय आचारप्रकारेण च दुर्गायाः अथवा पार्वत्याः नवभेदाः नवदुर्गाः इति नाम्ना ज्ञायन्ते। नाम्ना ताः शैलपुत्री, ब्रह्मचारिणी, चन्द्रघण्टा, कूष्माण्डा, स्कन्दमाता, कात्यायनी, भद्रकाली अथवा कालरात्रि, महागौरी, सिद्धिदात्री च। नवरात्रोत्सवे प्रतिदिनं भक्ताः प्रत्येकां दुर्गारूपम् आराधयन्ति। अद्य अहं नवदुर्गाणाम् सप्तमीं देवतां कालरात्रिं प्रति लघुवाक्येन वदिष्यामि। नवदुर्गासु सप्तमी देवी कालरात्रि अथवा भद्रकाली इत्येतेभ्यां नामभ्यां प्रसिद्धा। भक्तान् भयेभ्यः, दुर्जनेभ्यः, रोगेभ्यः च रक्षयति इयं भगवती। कृष्णवर्णा भद्रकाली दुर्गायाः रौद्ररूपा अस्ति। दारिकं, रक्तबीजं, चण्डमुण्डं, शुम्भनिशुम्भौ च एषा देवी उग्रकालीरूपेण एव निहन्ति स्म। कालरात्र्याः चतुर्भुजाः सन्ति। अस्याः वाहनं गर्दभः अस्ति। तस्याः दक्षिणहस्तौ सर्वदा भक्तान् आशीर्वदति। एषा सर्वदा भक्तान् करुणया रक्षन्ति। सा देवी करुणामयी, शुभकारिणी इत्यपि नाम्नभ्यां च ख्याता। तस्याः प्रीत्यै वयं तस्याः मूलमन्त्रं जपामः। ॐ देवी कालरात्रे नमः। ॐ देवी कालरात्रे नमः। ॐ देवी कालरात्रे नमः। सा देवी कालरात्रि अथवा भद्रकाली अस्मान् सर्वकष्टेषु दुरितेषु च रक्षतु। अस्मभ्यं ऊर्जं ददातु। अस्माकं जीवनम् ऐश्वर्यपूर्णं करोतु। ॐ देवी कालरात्रे नमः इत्युक्त्वा अहम् उपसंहरामि। धन्यवादः। नमो नमः।